क्षणे क्षणे यन्नवताम् उपैति तदेव रूपं रमणीयतायाः। अहं निधि तिवारी, कार्यक्रमस्य उद्घोषिका। नमस्करोमि सर्वान्। प्रियाः बान्धवाः, सौन्दर्यविषयिण्यः कल्पना न केवलं शरीरसम्बद्धाः किन्तु आत्मसम्बद्धाः। ता न केवलं लौकिक्यः अपितु दिव्या आध्यात्मिक्यश्च। मे प्रियजनाः, यत् प्रत्येकं क्षणं नवीनतां धारयति तदेव रमणीयतायाः स्वरूपं वर्तते। अत एव आयान्तु संस्कृत साप्ताहिकी इत्यस्मिन् कर्णप्रियसुधासागरे रमणीयतायाः अन्वेषणक्रमे सुभाषितप्रभागं शृण्वन्तु। अनुभागोऽयं प्रस्तूयते सहयोगिनया मम निधिना। न कश्चिदपि जानाति किं कस्य श्वो भविष्यति, अतः श्वः करणीयानि कुर्यादद्यैव बुद्धिमान्। साधु उक्तं भवत्या। समरसिकाः मे श्रोतारः, भवन्तः सर्वे मातुः भगवत्याः अनुकम्पया आनन्दमयाः, सुखिनः, स्वस्थाः च भवन्तु इति प्रार्थये। एतस्य कार्यक्रमस्यापि प्रसङ्गानुभागे भवन्तः श्रोष्यन्ति नरेन्द्रदत्तसेमवालेन भगवती स्तुतिः। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभाम्, सद्रत्नवन्मकरकुण्डलहारभूषाम्, देव्यायुधोर्जितसुनीलसहस्रहस्ताम्, रक्तोत्पलाभचरणाम्, भवतीं परेशाम्। प्रभागाय एतस्मै धन्यवादाः। अयि श्रोतारः, जिज्ञासा मानवस्य प्रवृत्तिः वर्तते, येन कारणेन नवीनाविष्काराः प्रकाशे आयान्ति। जिज्ञासा शान्तये मनुष्याः देशविदेशौ प्रत्यपि ज्ञानसंवर्धने उत्सुकाः भवन्ति। देशविदेशयोः घटनाम् आधृत्य साप्ताहिकी वार्तायाः प्रमुखवार्ताः कथयति मम समकक्षिणी सुषमा शर्मा। प्रधानमन्त्रिणा नरेन्द्र मोदिना उत्तराखण्डे पिथौरागढे 4,200 कोटिरूप्यकाणां विकास परियोजनानां लोकार्पणं शिलान्यासं च विहितः। विदेश मन्त्रालयेनोक्तं यत् अजय इति नामधेय अभियानान्तर्गतं भारतीय नागरिकान् निस्सारणाय एकं चार्टर विमानम् अद्य इस्राएल देशस्य तेल अलीव नगरं सम्प्राप्स्यति। पीवी सिन्धुः ताइपे देशस्य वेन सी ची सों पराभूय आर्कटिक मुक्त बैडमिंटन प्रतिस्पर्धायां प्रागुपान्त्यचक्रे प्राविष्टा। केन्द्रेण सेतु बन्धन योजनान्तर्गतं अरुणाचल प्रदेशे 18,150 रूप्यकात्मिकायाः 7 सेतोः परियोजनायाः अभिसंस्तुताः। धन्यवादाः भवत्यै। मे संस्कृत समुपासकाः श्रोतारः, भवन्तः यथा जानन्ति यत् ज्ञानप्रवाहे संवर्धने च गुरूणाम् उपदेशः दीपकस्य समानमेव प्रकाशयति अस्मान्। कार्यक्रमस्यास्य उपक्रमेऽपि भवतां सकलज्ञान संवर्धनाय उपस्थिताः वर्तन्ते श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य व्याकरण विभागस्य प्राध्यापकाः, संस्कृत कविश्च संस्कृत विद्वांसः प्रोफेसर दयाल सिंह महाभागाः। एतैः सह वार्तां विदधाति डॉक्टर युवराज भट्टराई। नमो नमः।
अद्यतने कार्यक्रमे अस्माभिः सह अतिथिरूपेण उपस्थितो वर्तते संस्कृत समाराधन तल्लिनः संस्कृत विद्वान् संस्कृत स्वयंसेवी संस्कृत संलग्न मानसः वैयाकरणः संस्कृत कविः प्रोफेसर दयालसिंहवर्यः आचार्यवर एतस्मिन् विशिष्टे संस्कृत साप्ताहिकी कार्यक्रमे तत्र भवते आकाशवाणी पक्षतः अकैतवं हार्दं स्वागतं व्याहरामि। धन्यवादाः। मान्यवर, एवं तु भवान् वैयाकरणः, परं भवान् सुकविरस्ति। अहं ज्ञातुमिच्छामि यत् काव्यं किं भवति, सामान्यभाषातः काव्यीयभाषायाः किं वैशिष्ट्यं भवति? वस्तुतः काव्यं विशिष्टं भवति इति सर्वे जानन्ति, परं केऽपि विषयाः काव्ये समावेशयितुं शक्यन्ते। तस्मात् काव्यस्य भाषा तादृशी भवेत् यस्मिन् शुष्कोऽपि विषयः सरसतामुपैतु। एवं तर्हि काव्यं वस्तुतः लोकरञ्जनाय अपि क्रियते, परन्तु हृदयहारी भवतु। एवं तत्र सामान्यभाषातः हृदयहारित्वम् अत्र अपेक्षते। एवम् अस्तु आचार्य। मान्य महोदय, संस्कृतसाहित्यम् एवं तु निगूढमस्ति, गम्भीरमस्ति, तद् भवद्भिः प्रतिपादितम्, परं संस्कृतसाहित्यं वैश्विकसाहित्यात् कथं विशिष्यते? कृपया तद्विषये अपि किञ्चित् श्रोतृजनेभ्यः प्रतिपाद्यताम्। वस्तुतः वयमद्य अनुभवामः यत् विश्वसाहित्ये अनेकाः विधाः वर्तन्ते। एवम् अथवा उपन्यासो भवतु, कथा भवतु, तत्र हिन्दी भाषायां मनोविनोद चुटकला इति अपि वक्तुं शक्यते। एवं तदपि वर्तते। हास्यकणिका तु वस्तुतः तादृशं साहित्यम् अस्माकं पूर्वपुरुषैरपि रचितम्। परम् इदानीन्तने काले वस्तुतः वयं ये ज्ञानविज्ञानसंवलिताः विषयाः सन्ति तेषामपि संस्कृतभाषायां प्रणयनं करणीयम्। तस्य वस्तुतः न्यूनता तु न तत् सर्वेषां पार्श्वे माने सर्वेषां दृष्टिपथे ताः रचनाः न यान्ति। अहं मन्ये यत् यतोहि यदि अद्य स्पर्धात्मकः कालः वर्तते तर्हि संस्कृतसाहित्ये संस्कृतवाङ्मयेऽपि तादृश्यः रचनाः भवेयुः ये न केवलं मनोरञ्जकाः स्युः, ज्ञानवर्धनपराः अपि स्युः, अपि तु विज्ञानसंवलिताः रचनाः अपि आधुनिकविज्ञानं ये आधुनिकविज्ञानस्य अपि यत्र समावेशो भवेत्। अस्तु आचार्य, अत्र बालानां कृते अपि संस्कृते साहित्यम् अपेक्षते। यद्यपि पञ्चतन्त्रादिकं कथाः भूरि श्लोकाः च उपलभ्यन्ते, परम् अधुनैव यद् भवद्भिः उल्लेखितं हास्यकणिका उत वा प्रहेलिका, तत् प्रहेलिका हास्यकणिकयोः मध्ये कः भेदः भवद्भिः अनुभूयते अथवा साम्यमेव अस्ति? प्रहेलिका तु वस्तुतः प्रश्नात्मको भवति, प्रश्नात्मिका भवति। परं तत्र याः हास्यकणिकाः ताः तु हृदये प्रविश्य आनन्दमुद्भावयन्ति। तो बालानां कृते वस्तुतः साहित्यं रचनीयम्। भवता सम्यक् प्रकारेण इयं समस्या अयं विषयः समुत्थापितः और अस्य कृते मम स्मृतिपथे आयाति यत् भवद्भिः अपि तादृशी रचना कृता या बालानां कृते अत्यन्तमेव हृदयहारी, ते आनन्दम् अनुभवितुं शक्नुवन्ति। यतोहि संस्कृतस्य प्रवेशः बालेषु अपि स्यात्। तो बालेषु गूढविषयाः तु नैव तेभ्यः रोचन्ते। तर्हि तेषां कृतेऽपि सम्यक् प्रकारेण ये तेषां कृते हास्यम् उत्पादयेयुः, तेषां मनोरञ्जनं भवेत्, ते सम्यक् प्रकारेण येषां गानं कर्तुं समर्थाः भवेयुः। प्रहेलिका अपि तेषां जिज्ञासां जागरयति। नूतनसन्दर्भम् आलक्ष्य प्रहेलिकाः निर्मेयाः। आचार्यवर, एवं तु नवीनरचनाकारैः उदीयमानैः कविभिश्च साकं भवतः सम्पर्कः निरन्तरं वर्तते। नवीनकवीनां लेखकानां ये संस्कृतं प्रति कीदृशः दृष्टिकोणः भवद्भिः अनुभूयते और तेषां मेलने च भवतः कीदृशः अनुभवः भवति? अयं वस्तुतः महत्वपूर्णः प्रश्नः। ये नूतनाः कवयः सन्ति तेऽपि स्वप्रतिभया नूतनानि काव्यानि रचयन्ति, अपि च केषाञ्चित् काव्यं श्रुत्वा इदमपि अनुभूयते यतोहि ते शास्त्रीया याव संस्कृतभाषायाः परम्परा वर्तते, वस्तुतः तेषां नूतनानां कवीनां कृतेऽपि तस्याः परम्परायाः अवगाहनं तु आवश्यकमेव। यदा ते तां परम्परां सम्यक् प्रकारेण अवबोधेयुः तदैव ते नूतनां रचनां कुर्वन्ति चेत् तत्र संस्कारः सम्यक् प्रकारेण तत्र काव्येऽपि भवति और श्रोतॄणामपि बुद्धौ हृदये च तेषां प्रवेशः भवति। ये नूतनाः रचनाकाराः भवन्ति
वस्तुतः ते नवीनां परिवेशमालक्ष्य रचनां कुर्वन्ति। एवम् आनन्दमयोऽयं विषयः, आनन्दयति अयं विषयः मम मनः, यत् वस्तुतः ते अधुनातने ये विषयाः यथा दूरभाषः वर्तते, मेट्रो यानं वर्तते, ये नूतनः दृश्यमानः पदार्थाः भवन्ति, या नूतनानि वस्तूनि भवन्ति, तानि आलक्ष्य तेषां कविता पाठो जायमानः वस्तुतः हृदयम् आनन्दयति। अस्तु आचार्य महोदय, एकं नितान्तं वैयक्तिकं प्रश्नं प्रष्टुमीहे, यदि भवान् मन्येत। अस्तु, भवता बाल्यादेव नेत्रदिव्याङ्गत्वं सम्मुखीक्रियते। अस्यां विपरीतपरिस्थितौ भवतः शैक्षणिकी यात्रा कीदृशी अवर्तत? किमपि अविस्मरणीयम् अनुभवं श्रोतृजनान् बोधयतु। वस्तुतः अयं प्रश्नः विशिष्टः, भावनात्मकः, तथापि मह्यं रोचते। वस्तुतः दिव्यांगता या दृष्टिबाधा तु मम चिरसङ्गिनी वर्तते। तो बाल्यकालादेव यदा दृष्टिबाधा अनुभूता, तदैव यदा विद्यालये प्रवेशितः, तदा ये भवतां कृते तु अनेकानि तत्र लेखन साधनानि भवन्ति, अस्माकं कृते सीमितानि एव आसन्। अस्माकं लेखनपत्रकं यद् भवति तदपि विशिष्टं भवति, सामान्यरूपेण स्थूलतरं भवति। तो एकस्य छात्रस्य कृते तत्र यदि एकस्यां कक्षायां 15-20 वा छात्राः पठन्ति स्म, तदा तेषां कृते एकमेव पुस्तकम् एकस्य विषयस्य उपलभ्यते। इदानीं कालः परिवर्तितः, परं तथापि महाविद्यालये यदा प्रवेशितः तदा तु मम पार्श्वे संस्कृतस्य तु सामग्री एव नासीत्। अहं प्रबोधितः यत् कथं संस्कृतं पठ्यते, तत्र साधनानि अपि न सन्ति, तत्र प्रवाचकाः ये पुस्तकं पठितुं समर्थाः तेऽपि न प्राप्यन्ते, तादृशं धनमपि नास्ति भवतां पार्श्वे। परं मया अयं सङ्कल्पः कृतः यत् यदि पठिष्यामि तु संस्कृतमेव पठिष्यामि। तेन संस्कृतं गृहीतं। तत्र सेंट स्टीफेन्स् महाविद्यालये ये आचार्याः आसन्, तत्र हर्षकुमार महोदयाः, तत्र डॉक्टर आशुतोष माथुर महोदयाः सम्प्रति अपि वर्तन्ते, डॉक्टर आर्य तत्र आसन्, आर्य महोदयाः। तैः अनेके सर्वेषां विषयाणां ध्वनि अङ्कनं कैसेट्स् रिकॉर्डर माध्यमेन तत्र ध्वन्यङ्कितम्। और सर्वेषां विषयाणां यत् ध्वन्यङ्कनम् आसीत् तन् मम पार्श्वे उपलब्धम्। तन्माध्यमेनैव मम अध्ययनं सम्यक् प्रकारेण जातम्। ध्वन्यङ्कनं भवद्भिः श्रूयते? श्रूयते, श्रुतमपि। सम्प्रति अपि मया केषाञ्चित् या ध्वनिपट्टिकाः सन्ति काश्चन, तेषां मया कम्प्यूटरीकरणं कृतम्। तत्र डिजिटल माध्यमेन तत्र स्वकीये सङ्गणके तानि पुस्तकानि ते ग्रन्थाः च तत्र समुपस्थापिताः। एवं संस्कृतेन दिव्यता अपि आनीता अत्र। एवम् अस्तु आचार्य। भवान् तु संस्कृतस्य सुख्यातः कवि, सभासु श्रोतृवृन्दः भवतः काव्यरसं पायम् आनन्दसागरे निमज्जति। सम्प्रति अपि भवान् किमपि नूतनं काव्यं संस्थाप्य निज काव्यरसेन श्रोतृजनान् आप्याययन्तु। अनेन सहैव अस्माकं समापनमपि भवेत्। एकां कवितां प्रस्तोतुं यदि मम कण्ठः सम्यक् प्रकारेण साहाय्यं प्रददाति तदा श्रावयामि। नूतनं परिवेशमालक्ष्य। स्वागतम्। सखा नूनं मदीयस्त्वं सखा नूनं त्वदीयोऽहम्, सदैव व्यापृतो बन्धो यथासि त्वं तथैवाहम्। यथा चिरकालपर्यन्तं त्वमन्तर्जालके लग्नः, तथैवाहं चिरन्तन दौर्भाषिकवार्ता मग्नः। कथं नौ सङ्गमः सम्भाव्यते कालो विचित्रोऽयम्, सदैव व्यापृतो बन्धो यथासि त्वं तथैवाहम्। यदा भावा अनेके मे मनःक्षेत्रे समायाताः, इमे सर्वेऽपि मौनं धारयन्तो व्यापृता जाताः। भवन्तो नोपलभ्यन्ते वदेयं किं वदेयं कम्, सदैव व्यापृतो बन्धो यथासि त्वं तथैवाहम्। श्रुतं नः सङ्गमार्थं कल्पते साञ्चारिकी क्रान्तिः, परं दूरं गतः स्वजनादितीयं किं मनोभ्रान्तिः। विमुञ्चति कर्णपटतन्त्रं न बालोऽयं न बालेयम्, सदैव व्यापृतो बन्धो यथासि त्वं तथैवाहम्।
बहुशोभनम् आचार्य, धन्यवादः। मान्य महोदय, भवता साक्षात्काराय नैजः समयः कल्पितः, एतदर्थं भवते धन्यता वचांसि समर्पयामि। धन्यवादः, अनुगृहीतोऽस्मि। धन्यवादः। श्रोतारः शृण्वन्तु, साम्प्रतं संस्कृत जगता सम्बद्धः संस्कृत दिग्दर्शन उपक्रमः अस्य कार्यक्रमस्य, यः प्रस्तूयते पुरुषोत्तम शर्मणा। उत्तराखण्ड संस्कृत अकादम्या बुधगुरुवासरयोः जनपदस्तरीयाः प्रतियोगिताः आयोजिताः। जनपदस्तरे आयोजितस्पर्धासु खण्डस्तरस्य विजेतारः प्रतिभागम् अकुर्वन्। राज्यस्तरीया प्रतियोगितापि शीघ्रं भविष्यति। रविवासरे अस्मिन् शुक्लप्रतिपदायां शारदीय नवरात्रपर्वणि वैदिकगणः इत्यनया संस्थया श्रीशिवशक्तिशतकं पुस्तकमाधृत्य राष्ट्रिया प्रतियोगिता आयोज्यते। संस्थायाः संस्थापकाध्यक्षः वत्सदेशराज शर्मा उक्तवान् यत् यूट्यूब दृश्यानाम् आधारेण विजेतुः निर्णयः भविष्यति। मध्यप्रदेशस्य उज्जैन नगरस्थेन महर्षि शान्दीपनि राष्ट्रिय वेदविद्या प्रतिष्ठानेन अक्टोबर् 27 व्याख्यानम् आयोजयिष्यते, यत्र वेदव्याख्यायां प्रातिशाख्य भूमिका महत्त्वं चेति विषये परिचर्चा भविष्यति। धन्यवादाः भवते। श्रोतृवृन्दाः, सम्प्रति उपक्रमो आगतः बालवल्लरी इत्याख्यस्य प्रभागस्य। एनं प्रभागं बालानां मोदनाय मनोरञ्जनाय च प्रस्तौति मम सहयोगिनी साधना शर्मा। बालाः, अद्य अहम् एकां कवितां श्रावयामि। कवितायाः शीर्षकः अस्ति नानावर्णानि पुष्पाणि। रक्तपुष्पम् आनय, रक्तपुष्पम् आनय, गणेशाय समर्पय, गणेशाय समर्पय। श्वेतपुष्पम् आनय, श्वेतपुष्पम् आनय, शारदायै अर्पय, शारदायै अर्पय। नीलपुष्पम् आहर, नीलपुष्पम् आहर, नारायणाय उपहर, नारायणाय उपहर। सुवर्णपुष्पम् आहर, सुवर्णपुष्पम् आहर, सदाशिवाय उपहर, सदाशिवाय उपहर। श्रोतारः, अस्माकं संविधाने उल्लिखितानां भाषाणाम् अस्मान् सूत्रेण बध्नाति। एक भारतं श्रेष्ठ भारतम् इत्यस्मिन् उपक्रमेऽपि विभिन्नासु भाषासु वाक्यानि कथयति मम सहयोगिनी मुदिता वेतालः। प्रथमं वाक्यमस्ति, उपनिषदः हिन्दूधर्मस्य महत्वपूर्णाः श्रुतिधर्मग्रन्थाः सन्ति। पहला वाक्य है, उपनिषद हिंदू धर्म के महत्वपूर्ण श्रुति ग्रंथ हैं। तो मौनी में उपनिषद हिंदू धर्मक बहुते महत्वपूर्ण श्रुति धर्म ग्रंथ हैं। द्वितीयं वाक्यमस्ति, उपनिषदां संख्या 800 प्राया अस्ति। दूसरा वाक्य है, उपनिषदों की संख्या लगभग 108 है। तो मौनी में उपनिषद लगभग 108 हैं। तृतीयं वाक्यमस्ति, मुख्याः उपनिषदः 13 सन्ति। तीसरा वाक्य है, मुख्य उपनिषद 13 हैं। तो मौनी में मुख्य उपनिषद 13 हैं। धन्यवादाः। साधुवादाः भवत्यै। प्रियमित्राणि, कार्यक्रमस्य नूतनतायै भवतां प्रतिक्रियाः अस्मान् प्रेरयन्ति। एतदर्थं वयं कृतज्ञताम् अपि प्रकटयामः। भवन्तः कार्यक्रमसम्बद्धाः स्वीय प्रतिक्रियाः ईमेल माध्यमेन प्रेषयितुं च प्रार्थ्यन्ते। अस्माकं ईमेल सङ्केतो वर्तते sanskritsaaptahiki@gmail.com इति। साम्प्रतं तु समागतास्ति अस्य अङ्कस्य विरामवेला। नमो नमः।